महालक्ष्मीस्तुतिः। अगस्त्युवाच मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्वं श्रीरूपेन्द्रः सदने मदनैकमातः ज्योत्स्नासि चन्द्रमसि चन्द्रमनोहरास्ये सूर्ये प्रभासि च जगत्त्रितये प्रभासि लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्वं जातवेदसि सदा दहनात्मशक्तिः वेदास्त्वया जगदिदं विविधं विदध्यात् विश्वम्भरोऽपि बिभ्रूयादखिलं भक्त्या लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्वत्यक्तमेतत् अमले हरते हरोऽपि त्वं पासि हंसि विदधासि परावरासि इड्यो बभूव हरिरप्यमले त्वदाप्त्या लक्ष्मी प्रसीद सततं नमतां शरण्ये। शूरः स एव सगुणी सबुधः स धन्यो मान्यः स एव कुलशीलकलाकलापैः एकः शुचिः स हि पुमान् सकलेऽपि लोके यत्रापतेत्तव शुभे करुणाकटाक्षः यस्मिन् वसे क्षणमहो पुरुषे गजेष्वे स्त्रैणे तृणे सरसि देवकुले गृहेन्ने रत्ने पतत्रिणि पशौ शयने धरायां सश्रीकमेव सकले तदिहास्ति नान्यत् त्वत्स्पृष्टमेव सकलं शुचितां लभेत त्वत्यक्तमेव सकलं त्वशुचिः लक्ष्मी वन्दाम यत्र च सुमङ्गलमेव तत्र श्रीविष्णुपत्नीकमले कमलालयेऽपि लक्ष्मीं श्रियं च कमलालयां च पद्मां रमां नलिनयुग्मकरां च मां च क्षीरोदजामृतकुम्भकरामिरां च विष्णुप्रीतामिति सदा जपतां क्व दुःखम् ये पठिष्यन्ति च स्तोत्रं मद्भक्त्या मत्कृतं सदा तेषां कदाचित् सन्तापो मास्तु मास्तु दरिद्रता मास्तु चेष्टवियोगश्च मास्तु सम्पत्तिसंक्षयः सर्वत्र विजयश्चास्तु विच्छेदो मास्तु सन्ततेः। श्रीर्वाच एवम् अस्तु मुने सर्वं यः त्वया परिभाषितम् एतत् स्तोत्रस्य पठनं मम सान्निध्यकारणम् इति श्रीस्कन्दमहापुराणे काशीखण्डे अगस्त्यकृता महालक्ष्मीस्तुतिः सम्पूर्णा।